एकविंशम संभाषणम वार्षिकोत्सवसंरम्भः स्वः वार्षिकोत्सवः भविष्यति खलु तन्निमित्तं सर्वसज्ज्ञाताः अभवन्किं भवान् वदतु विजय कह कह किमकिम करिष्यति इति शङ्करः राकेशः विशाखः च सभायाः अलंकारं करिष्यन्ति अमरः प्राणेशः च आसनव्यवस्थां द्रक्ष्यतः मण्डपस्य अलङ्कारम् के करिष्यन्ति उषा तस्याः सख्यः च मण्डपालङ्कारम् करिष्यन्ति दीपालङ्कारम् के करिष्यन्ति नन्दीशः इत्यादयः दीपालङ्कारम् करिष्यन्ति मुख्यातिथिम् कः आनेष्यति मुख्यातिथिम् अहमेव आनेष्यामि मुरळिः तम् प्रेषयिष्यति अध्यक्षः स्वयमेव आगमिष्यति उत कोऽपि तम् आनेष्यति अध्यक्षः स्वयमेव आगमिष्यति प्रार्थनाम् रमा उषा च गास्यतः मालार्पणम् अहम् मुरळिः च करिष्यावः श्वः कार्यक्रमः व्यवस्थितम् यथा स्यात् तथा त्वम् పరిశిల ఇశ్యసినను తత్ర సందేహా ఏవం ఆస్తు వయం సర్వే సమ్య కార్యక్రమం కరిశ్యామా తరిహి శోహ మేలిశ్యామి అహం శిగ్రమ ఆగవిశ్యామి